सर्वेभ्यो नमो नमः। भवतां समेषाम् उपनिषदां परिचयः इत्यस्मिन् पाठे स्वागतं। तत्र पूर्वं भवन्तः आरण्यकशब्दस्य अर्थः कः इति विषयम् अधिकृत्य सम्यक्तया अधीतवन्तः। आरण्यकग्रन्थानां स्वरूपं किं भवति इत्यस्मिन् विषये अपि पठितवन्तः। प्रमुख आरण्यकग्रन्थानां परिचयः, तत्र तैत्तरीयारण्यक, बृहदारण्यक इत्यादि आरण्यकानां विषये ज्ञातवन्तः। आरण्यकग्रन्थानां प्रतिपाद्यविषयः कः? तत्र आरण्यकग्रन्थानां मुख्यप्रतिपाद्यविषयः अस्ति प्राणविद्या। तत् प्राणविद्याविषये, ब्रह्मविद्याविषये भवन्तः ज्ञातवन्तः। इदानीम् उपनिषदां विषये भवन्तः ज्ञास्यन्ति। तत्र वैदिकवाङ्मये आरण्यकग्रन्थानन्तरम् उपनिषदां क्रम आयाति। तत्र कः वैदिकवाङ्मयः? पूर्वं संहिताग्रन्थः, ब्राह्मणग्रन्थः, आरण्यकग्रन्थः, तत्पश्चात् उपनिषदां क्रमम् आयाति। तत्र वेदान्तसारस्य ग्रन्थकारः आचार्यसदानन्दः कथयति वेदान्तो नाम उपनिषदः प्रमाणम्। तत्र वैदिकवाङ्मयस्य या सीमा अस्ति तत् सीमा उपनिषत्सु अवसीयते। उपनिषत्पर्यन्तमेव वैदिकवाङ्मयस्य सीमा अस्ति। वैदिकवाङ्मयस्य अन्तिमभागत्वात् उपनिषद्ग्रन्थाः वेदान्तनाम्ना प्रसिद्धाः सन्ति। तत्र उपनिषद्ग्रन्थेषु आत्मज्ञानं, मोक्षज्ञानं, ब्रह्मज्ञानञ्च एतेषां तत्त्वानां प्राधान्यत्वात् एते आत्मविद्या, मोक्षविद्या, ब्रह्मविद्या नामभिः अपि कथ्यते। आचार्यशङ्कराचार्यः स्वीकरोति यत् आत्मविस्मृतिपूर्वकं श्रद्धया भक्त्या च ये ब्रह्मविद्यां लभन्ते, यदा पर्यन्तम् आत्मविस्मृतिर्न भवति तदा पर्यन्तं श्रद्धा भक्ति न भवति। श्रद्धां विना, भक्त्या विना ब्रह्मविद्यायाः प्राप्तिर्न भवति। तेषां गर्भवास जन्म मरण जरा रोगाद्यवर्ग विनाशयति। तञ्च पुनरपि जननं पुनरपि मननं पुनरपि जननी जठरे शयनम् इत्यादि जन्मनः गर्भस्रावरूपः यः दुःखः भवति, मरणे यः दुःखः भवति, तद्दुःखस्य नाशं ब्रह्मविद्यामनन्तरमेव भवति, ब्रह्मज्ञानानन्तरमेव भवति। ज्ञेयं परं ब्रह्म च गमयति। तेषाम् अविद्यादि संसारकारणं समूलं विनाशयति। यः अविद्या संसारस्य कारणमस्ति तत् ब्रह्मविद्या आत्मविद्या समूलं विनाशयति इत्युपनिषत्। उपनिपूर्वकस्य सद्धातोः इत्येवम् अर्थकारणात् इति अस्मिन् पाठे भवन्तः उपनिषत् शब्दस्य को अर्थः इति विषयम् अधिकृत्य पठिष्यन्ति। उपनिषदां कालनिर्धारणविषये, प्रमुखोपनिषदां विषये, तत्प्रतिपाद्यविषये च पठिष्यन्ति। एवमेव उपनिषदस्य कः अर्थः इति भवन्तः ज्ञास्यन्ति। उपनिषदां विषये ज्ञास्यन्ति, उपनिषदां वर्णविषये ज्ञास्यन्ति। प्रमुख उपनिषद्ग्रन्थानां परिचयः, तत्प्रतिपाद्यविषयः कः इति भवन्तः ज्ञास्यन्ति। उपनिषत् शब्दार्थः कालस्य। उपनिषत् शब्दस्य को अर्थः? तस्य कः कालः? कस्मिन् काले उपनिषदां रचना जाता? तत् प्रथमम् उपनिषत् शब्दार्थः उपनि उपसर्गपूर्वकात् विसरण गत्यवसानार्थकात् सद्लृधातोः क्विप् प्रत्यये उपनिषत् शब्दो निष्पद्यते। उप इत्यस्य समीपे नि निश्चयेन सत् स्थानमिति। तत्त्वज्ञानार्थम् अर्थात् तत्त्वज्ञानार्थं गुरोः समीपे सविनयं स्थितिः उपनिषत् इत्युच्यते। तत्त्वज्ञान प्रतिपादनात् एतत् विषयकाः ग्रन्थाः अपि उपनिषत् इत्युच्यन्ते। तत्र सद्धातोः अर्थत्रयम् आश्रित्य
उपनिषत् शब्दार्थः निष्पद्यते यत् या संसारबीजभूतां संसारस्य यः कारणमस्ति अविद्यां तां नाशयति यया ब्रह्मप्राप्तिः ब्रह्मज्ञानं वा भवति यया च मानवानां दुःखावसादः भवति। यदा पर्यन्तं ब्रह्मज्ञानं न भवति ब्रह्मप्राप्तिः न भवति आत्मज्ञानं न भवति तदा पर्यन्तं दुःखावसादः मानवानां दुःखावसादः न भवति। ब्रह्मज्ञानानन्तरम् आत्मज्ञानानन्तरमेव दुःखावसादः भवति। तद् दुःखावसादः उपनिषद् ज्ञानादनन्तरमेव भवति सा उपनिषदिति। अतः श्रीशङ्कराचार्यः अविद्यानाशनं दुःखनिरोधं ब्रह्मप्राप्तिं च इत्यर्थत्रयम् आश्रित्य एकमर्थमस्ति उपनिषद् इत्यस्य अविद्यानाशनं, द्वितीयमस्ति दुःखनिरोधं, तृतीयमस्ति ब्रह्मप्राप्ति। उपनिषत् शब्दं ब्रह्मविद्याद्योतकत्वेन स्वीकरोति। उपनिषद् इत्यनेन ज्ञानेन उपनिषद् पठनेन अविद्यानाशनं भवति। यदा अविद्यायाः नाशः भवति तदा दुःखनिरोधमपि भवति। दुःखनिरोधानन्तरं ब्रह्मप्राप्तिश्च भवति इति। अतः उपनिषदः ब्रह्मविद्या प्राप्त्यर्थं पठिष्यन्ति। एवमेव आचार्य शंकराचार्यः स्वीकुर्वन्ति। उपनिषत् उप समीप नि निश्चयेन सदलि इति धातुः तस्य अर्थः अस्ति विसरणगत्यवसादनयाः। तत्र उपनि उपसर्गपूर्वक सदृ धातोः क्विप् प्रत्यये उपनिषत् पुनः पदान्त पदसंज्ञायां सु तस्य लोपे चरत्वे उपनिषत् शब्दः निष्पद्यते। उपनिषदां रचनाकाल विषये विद्वत्सु मतैक्यं नास्ति। विदुषां मतमस्ति यत् बुद्धावतारात् प्राक् छान्दोग्य बृहदारण्यक केन ऐतरेय तैत्तरीय कौशीतकी कठोपनिषदां रचना जाता। लोकमान्य तिलक महोदयेन उपनिषत् साहित्य विषये गंभीराध्ययनं विधाय पाश्चात्य विदुषां मतानि प्रत्याख्यातानि। तेनोक्तं वैदिक ग्रंथानां कालविषये पाश्चात्य विदुषां मतानि भ्रममूलकानि। ते ज्योतिषगणनानुसारं वैदिक रचनाकालः 540 ख्रीष्टाब्दः पूर्वं स्वीकुर्वन्ति। एवमेव उपनिषदां कालविषये अपि मैत्रायणीय उपनिषद् अस्ति। तत्र 1800 पर्यन्तं पूर्वं स्वीकुर्वन्ति। उपनिषदां वर्णविषयः कः अस्ति एतद्विषये अस्माभिः पठिष्यन्ति। वेदानां विषयदृष्ट्या प्रामुख्येन त्रयो विभागाः सन्ति। कर्म, उपासना, ज्ञानञ्च। ज्ञानस्य प्रतिपादकाः ग्रन्थाः उपनिषदः। कर्मं तु संहिताग्रन्थानां विषयः। उपासनापि संहिताग्रन्थानाम् अथ च ब्राह्मणग्रन्थानां विषयः। ज्ञानञ्च प्रतिपादकाः ग्रन्थाः उपनिषदः सन्ति ये मोक्षसाधनमार्गं निर्दिशन्ति। उपनिषत्सु विद्या द्विधा परा अपरा चेति। परा अर्थात श्रेष्ठ विद्या। सएव श्रेष्ठ विद्या ब्रह्मविद्या। यस्याः विद्यायाः प्रतिपादक ग्रन्थाः सन्ति उपनिषदः। अपरा विद्यास्ति कर्म प्रधानत्वात् कर्म विद्या। यत्र प्रधान कर्म एव अस्ति। कर्म विद्यायाः फलोपलब्धिः कालान्तरे भवति। किन्तु ब्रह्म विद्यायाः यः फलः तस्य उपलब्धिः तत्कालमेव फलदायिनी सा विद्या अस्ति ब्रह्मविद्या। तद्विद्या कर्मफलानि विनश्वराणि। किन्तु ब्रह्मविद्यायाः फलम्
अविनश्वरं कर्मविद्यायाः फलं तु विनश्वरमस्ति, नष्टं भवति, किन्तु ब्रह्मविद्यायाः यः फलमस्ति स अविनश्वरं, कदापि नष्टं न भवति, अमरं च भवति। यद्यपि अपरा विद्या मुक्तेः कारणं भवितुं नार्हति, किन्तु परा विद्या मोक्षप्रदायिनी वर्तते। परा विद्यायाः एव मोक्षं भवितुमर्हति, तथापि अपरा विद्याद्वारा परा विद्यायाः मोक्षफलस्योपलब्धिः कर्तुं शक्यते। पूर्वम् अपरा विद्या, तत्पश्चात् परा विद्या, परा विद्यायाः अनन्तरमेव मोक्षफलस्योपलब्धिः कर्तुं शक्यते। तत्र विद्या एका परा अपरा। यः परा विद्या अस्ति सा ब्रह्मविद्या अस्ति, सा उपनिषत्सु प्राप्यते, कर्मविद्या वेदांगादिषु प्राप्यते। प्रमुखाः उपनिषद्ग्रन्थानां परिचयः। ते प्रमुख उपनिषद्ग्रन्थाः सन्ति, येषां संख्या 102 मन्यन्ते, तथापि तत्र 11 उपनिषद् एव मुख्यत्वेन मन्यन्ते। तत्रापि ईश, केन, कठ, माण्डूक्य, बृहदारण्यक इत्यादि उपनिषदाः सन्ति। तेषां परिचयः अस्माभिः ये मुख्याः उपनिषदः सन्ति तेषां परिचयः प्रस्तूयते। प्रथमम् ईशावास्योपनिषत्। शुक्लयजुर्वेदस्य इयम् उपनिषत्। शुक्लयजुर्वेदस्य माध्यन्दिनसंहितायाः अन्तिमश्चत्वारिंशत्तमो अध्यायः ईशावास्योपनिषत् नाम्ना विधीयते। अत्र 18 मन्त्राः सन्ति, यत्र ज्ञानकर्मणोः समन्वयस्य बीजमुपलभ्यते। इयम् उपनिषत् पद्यात्मिका अस्ति। अस्य नामकरणम् ईशावास्यमिदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचित् धनम्। अस्य प्रथमं मन्त्रस्य ईशावास्यपदम् अधिकृत्य कृतमस्ति। लघ्वी अपि इयम् उपनिषत् वैज्ञानिकस्य गाम्भीर्यं तथा भारतीयसनातनसंस्कृतेः वैशिष्ट्यं संक्षेपेण प्रस्तौति। तत्र द्वितीयमस्ति केनोपनिषत्। इयं सामवेदस्य तवल्कारशाखायाः सम्बद्धा अस्ति। इयं ब्राह्मणोपनिषदपि कथ्यते। अत्र 4 खण्डेषु प्रथमे ब्राह्मणयोः निर्गुणरूपस्य वर्णनमस्ति। द्वितीये ब्राह्मणो रहस्यमयं स्वरूपं, तृतीये चतुर्थे ब्राह्मणो महिम्नो वर्णनं कृतमस्ति। नामकरणे ईशावास्योपनिषद् एव अनुकरणकृतमास्ते। केनोसितं पतति अस्य प्रथमपद्यस्य केन पदमाधृत्य एव अस्याभिधानं कृतं विद्यते। इयम् उपनिषत् आधिदैविक रूपकद्वारा आध्यात्मिक आकाशे परम ज्योतिः स्वरूपस्य परमात्मनः अनुभूतिं कारयन्ति। परम सत्यस्य दर्शनविधिं प्रस्तौति। तत्र एतदनन्तरं कठोपनिषत्। कृष्ण यजुर्वेदस्य कठशाखायाः एको भागो अस्ति कठोपनिषत्। अस्यां 2 अध्यायौ, प्रत्येकम् अध्याये च 3 वल्लयः सन्ति। प्रथमाध्याये यम नचिकेत उपाख्यानद्वारा आत्मनः ब्राह्मणस्य व्याख्या कृता अस्ति। प्रारंभे गौतमवंशीय अरुणपुत्रेण ऋषिणा उद्दालकेन विश्वजिन्नाम्नि यज्ञे गोदानस्य व्रतो गृहीतः। यदा यज्ञे कतिपय वृद्धधेनूनां दानं दीयमान आसीत्, तदानीं कुमारस्य नचिकेतस्य मनसि आस्तिकभावः समुत्पन्नः। फलतश्च श्रद्धाभावेन परिपूर्णः सः पितरम् उवाच, हे पितः, भवान् मां कस्मै दास्यति? पुनः पुनः
बारंबार प्रक्षेण उद्दालकः स्वपुत्रम अकथयत् अहम त्वां मृत्तवे अर्थात यमराजाय दास्यामि। पिता स्वपुत्रं यमराजाय दास्यति। तत्पश्चात् यः नचिकेतः ब्रह्मविद्याविषयकः प्रश्नः करोति तदा आत्मज्ञानमपि प्राप्नोति यमराजात् इति कठोपनिषद वर्णितमस्ति। तत्पश्चात् प्रश्नोपनिषद अथर्ववेदस्य उपनिषदीयम् अथर्ववेदस्य पिप्पलादसंहितायाः ब्राह्मणग्रन्थस्यैको भागः प्रश्नोपनिषद नाम्ना विख्यातः। अस्याम् उपनिषदि सुकेशा, सत्यवान, आश्वलायन, भार्गव, कात्यायन, कबंधीय प्रभृतीनां शरणां ऋषीणां ब्रह्मतत्त्वजिज्ञासा विषयक प्रश्नानाम् उत्तराणि प्रदत्तानि। पूर्वं प्रश्नाः सन्ति, तदुत्तरं तेषां प्रश्नानाम् उत्तराणि प्रदत्तानि सन्ति प्रश्नोपनिषदि। तदनन्तरं मुण्डकोपनिषत् अथर्ववेदस्य शौनकशाखायाः सम्बद्धा उपनिषत् अस्ति। अत्र त्रयः मुण्डकाः सन्ति। अस्य नामकरणमपि मुण्डनामधेयान् साधूनाम् आधृत्य कृतमस्ति। अत्र अपराविद्यायाः रहस्यम् अवबोधितम् अस्ति। अत्र ब्राह्मणः अथर्वङ्गिरिषेः ज्ञानं दत्तं सा विद्या या विमुक्तये। पराविद्या एव ब्रह्मज्ञानप्रदायिनी, अर्थात् पराविद्या ज्ञानानन्तरमेव मोक्षं भवति। यदा पर्यन्तं पराविद्यायाः ज्ञानं न भवति तदा पर्यन्तं मोक्षं न भवति। एतदनन्तरं माण्डूक्योपनिषत्। इयमुपनिषत् अतीव लघ्वी वर्तते, परन्तु विषयो अस्य वैशाल्यं नूनं बिभर्ति। अस्याम् उपनिषदि केवलं 12 वाक्यानि सन्ति। अस्याम् उपनिषदि चतुष्पादस्य आत्मनो अतीव मार्मिकं रहस्यं च विवेचनमस्ति। 4 शृङ्गा त्रयोऽस्य पादाः इत्यादि। ओङ्कारस्यापि अस्याम् उपनिषदि विशदं विवेचनमस्ति। ओङ्कारे 3 मात्राः सन्ति। चतुर्थो अंशः ओङ्कारस्य मात्रारहितः एव अस्ति। 3 मात्रा अस्ति अर्थात् प्लुत अस्ति। अनेनैव प्रकारेण चेतनस्य 4 अवस्थाः भवन्ति। ताश्च अवस्थाः तथा चेतनमनुष्यः अस्ति, तस्य जागृत अवस्था, स्वप्नावस्था, सुषुप्ति अवस्था तथा च अन्तिमा अवस्था तुरीया अवस्था, यत्र किमपि ज्ञातुं न भवति। चेतनस्यापि अवस्थानुसारेण 4 संज्ञाः भवन्ति। वैश्वानर यदा जागृत अवस्थायां भवति तदा वैश्वानरः भवति। यदा स्वप्न अवस्थायां भवति तदा तैजसः, सुषुप्ति अवस्थायां राज्ञः, एवञ्च तुरीय अवस्थायां विश्वश्च सम्पूर्ण विश्वः भवति। आत्मनः तुरीय अवस्था विशुद्धावस्था वर्तते। इयम् उपनिषत् अथर्ववेदस्य वर्तते। तत्पश्चात् तैत्तरीयोपनिषत्। तैत्तरीय आरण्यकस्य 7म्, 8म्, 9म् खण्डानां सम्मिलितम् अभिधानं तैत्तरीयोपनिषदिति वर्तते। अस्याम् उपनिषदि 3 वल्लयः भवन्ति। शिक्षावल्ली, भृगुवल्ली, आनन्दवल्ली च। प्रत्येकवल्लयः अनेक अनुवाकेषु विभक्ताः सन्ति। अत्र शिक्षावल्यां शिक्षाप्राप्तये शिष्याय आचार्यः समावर्तनकाले गार्हस्थ्यजीवनोपयोगिनः उपदेशान् उपदिशति। सत्यं वद, धर्मं चर, स्वाध्यायान्मा प्रमदः, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। यानि अनमद्यानि कर्माणि तानि
सेवितव्यानि नो इतराणि। इत्थं संपूर्णा शिक्षावल्ली ब्रह्मचारी जीवनोपयोगी वर्तते। एतदनन्तरम् ऐतरेयोपनिषत् ऐतरेयारण्यकस्य चतुर्थाध्यायात् षष्ठाध्यायपर्यन्तस्य नाम ऐतरेयोपनिषत् वर्तते। अस्याम् उपनिषदि त्रयः अध्यायाः सन्ति। एतेषु द्वितीय तृतीय अध्यायौ तु एकैकस्य खण्डस्य स्तः। प्रथमाध्याये च त्रयः खण्डाः सन्ति। प्रथमाध्याये सृष्टेः वर्णनमस्ति। केन प्रकारेण शरीरस्य तेषाम् अवयवानाम् उत्पत्तिर्भवति इति ऐतरेयोपनिषदि सुष्ठु वर्णितमस्ति। तत्र शरीरस्य रचना जलात् भवति इत्यपि सम्यक्तया वर्णितमस्ति छान्दोग्योपनिषत्। सामवेदस्य ताण्ड्यशाखायाः अष्टमः प्रपाठकः एव छान्दोग्योपनिषत्। छान्दोग्योपनिषत् शब्देन अभिधीयते। अस्याः उपनिषदः प्रारम्भः उद्गाथोपासनातः भवति। ओङ्कारोपासना एव ब्रह्मविद्यानां सङ्कलनमस्ति। मधुविद्या, पुरुषविद्या, अग्निविद्या, प्राणविद्या, वैश्वानरविद्या, भूमाविद्या, आत्मविद्या प्रभृतीनां विद्यानां वर्णनमस्ति। अस्यामेव उपनिषदि समुपलभ्यते। प्राचीनतमा गभीरतमा उपनिषदियं ब्रह्मज्ञानस्य प्रतिपादिका अस्ति। बृहदारण्यकोपनिषदियं न केवलं तत्त्वज्ञानदृष्ट्या अतीव प्रामाणिका वर्तते, अपितु आकारदृष्ट्यापि अतीव विशालमस्ति। षडध्यायः समन्वितेऽस्मिन् उपनिषद्ग्रन्थे याज्ञवल्क्यस्य ब्रह्मविषयकं तत्त्वज्ञानमासीत्। तत्र याज्ञवल्क्यः स्वपत्नीं मैत्रेयीम् आत्मविषयकं ब्रह्मविषयकं ज्ञानं प्रददाति। तत्र विस्तरेण निरूपितमस्ति। श्वेतरोपनिषत् इयम् उपनिषत् कृष्णयजुर्वेदीया वर्तते। अस्याम् उपनिषदि षडध्यायाः सन्ति। तत्र प्रथमे अध्याये 16 श्रुतयः, द्वितीये अध्याये 17 श्रुतयः, तृतीये अध्याये 21 श्रुतयः, चतुर्थे अध्याये 22 श्रुतयः, पंचमे अध्याये 14 श्रुतयः, षष्ठे चाध्याये 23 श्रुतयः सन्ति। अस्याम् उपनिषदि जीवतत्त्वस्य, ब्रह्मतत्त्वस्य, प्रकृतितत्त्वस्य च वर्णनं सविस्तरं समुपलभ्यते। उपनिषदां महत्त्वं। वैदिकवाङ्मये उपनिषदां महत्त्वं किमस्ति एतत् भवन्तः ज्ञास्यन्ति। उपनिषदां महत्त्वं न केवलं भारतीयैः अपितु पाश्चात्यैरपि विद्वद्भिः निर्विवादम् उररीक्रियते। उपनिषदः हि भवाब्धिः संतारिकाः। अत्र अब्धि इत्युक्ते समुद्रः। आधि व्याधि संतप्तमानस संतर्पिकाः मायामोहनिबद्ध जीवाधि विनाशन हेतवः तात्विज्ञानप्रभासंतापेन मानव अंतःकरण प्रदीपकाः सुखशान्तिदायकाः च उपनिषदः सन्ति। आध्यात्ममीमांसायाः देदीप्यमानरत्नभूताः इमाः सर्वेपि भारतीयेषु दर्शनेषु उपनिषदां प्रभावः स्फुटम् अवलोक्यते। तत्र भारतीयसंस्कृतौ अध्यात्मतत्त्वस्य समन्वयस्य श्रेयः उपनिषदामेव। एता हि दुःखादिव्याधिविशीर्ण जगत् दुःखनिवृत्त्यै, पापविमुक्तये, आनन्द अवाप्तये, निर्वाणप्राप्तये च राजमार्गं प्रदर्शयन्ति उपनिषदः। जराव्याधि पीडितो मानवः स्वाभीष्टलक्ष्यप्राप्तये उपनिषदामेव शरणं कामयते। अतएव सर्वत्र उपनिषदां स्तुतिः संश्रूयते। अस्मिन् पाठे भवन्तः उपनिषदां
विषये सम्यक् रूपेण ज्ञातवन्तः। तत्र सर्वप्रथमम् उपनिषत् शब्दार्थः, कालश्चैति विषये ज्ञातवान्। तत्र वर्णविषये च अधीतवन्तः। उपनिषत्सु वेदानां सारभागः सरलया अभिव्यक्त्या प्रश्नोत्तररूपेण आख्यायिका समन्वयेन च रुचिरां शैलीम् आश्रित्य प्रतिपाद्यते। उपनिषदः एताः जीवनेः शान्तिप्रदायिकाः, आदिव्याधिनिरोधिकाः, मनसः शान्तिदाः, आत्मनश्च प्रसादिकाः, अविद्या अन्धतं विनाशात् ज्ञानप्रभा प्रसारिकाः, सर्वशास्त्रमूर्धन्यत्वेन समुद्धृताश्च सन्तीति एतासां महत्त्वम् अक्षुण्णमस्ति। प्रमुखोपनिषद्ग्रन्थानां परिचयः अपि भवन्तः प्राप्तवन्तः। एतदनन्तरम् अग्रिमे पाठे भवन्तः पञ्चमहायज्ञानां विषये पठिष्यन्ति। तत्र पञ्चमहायज्ञाः ब्रह्मयज्ञ, देवयज्ञ, पितृयज्ञ, भूतयज्ञ, नृयज्ञ इति। इत्येतेषां यज्ञानां विषये भवन्तः सम्यक्तया अग्रिमे पाठे पठिष्यन्ति।